श्री गणेशाय नमः। अथ श्री गणेशलक्ष्मी स्तोत्र। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम् ओं ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। अथ श्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरणमयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपभये श्रीर्मा देवी रजुषतां कांसोऽस्मितां हिरण्यप्राकारा मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपभये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातु वनस्पतिस्तौ वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठा मलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपभये श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकलितवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरणमयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरणमयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। अथ श्री कनकधारा स्तोत्रम्। अङ्गं हरिः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुरविदधति वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदवीभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविदविशोऽपि
ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः बाह्वन्तरे मधुजितः स्त्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्धम् मन्दालसं च मकरालयकन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्डे दुष्कर्मघर्ममपनीय चिराय दूरम् नारायणप्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधि सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यं दिगहस्तिभिः कनककुम्भमुखावसृष्ट स्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रं कृतिमं दयायाः स्तुवन्ति ये स्तुतिभिरमीभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः। अथ श्री अष्टलक्ष्मी स्तोत्रम्। सुमनसवन्दितसुन्दरि माधवि चन्द्रसहोदरि हेममयि मुनिगणमण्डितमोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते पङ्कजवासिनि देवसुपूजित सद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदन कामिनि आदिलक्ष्मि सदपालय माम् अहि कलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदन कामिनि धान्यलक्ष्मि सदपालय माम्
जय वर वर्णिनि वैष्णवी भार्गवी मंत्र स्वरूपिणी मंत्रमये सुरगण पूजित शीघ्र फलप्रद ज्ञान विकासिनी शास्त्र नुते भव भय हारिणि पाप विमोचनि साधु जनाश्रित पादयुते जय जय हे मधुसूदन कामिनि धैर्य लक्ष्मी सदपालय माम् जय जय दुर्गति नाशिनि कामिनि सर्वफल प्रद शास्त्रमयि रथ गज तुरग पदादि समावृत परिजन मंडित लोकनुते हरिहर ब्रह्म सुपूजित सेवित ताप निवारिणि पादयुते जय जय हे मधुसूदन कामिनि गज लक्ष्मी रूपेण पालय माम् अहि खगवाहिनि मोहिनि चक्रिणि राग विवर्धिनि ज्ञानमये गुण गणवारिधि लोकहितैषिणि स्वर सप्त भूषित गान नुते सकल सुरासुर देव मुनीश्वर मानव वंदित पादयुते जय जय हे मधुसूदन कामिनि संतान लक्ष्मी त्वं पालय माम् जय कमलासनि सद्गतिदायिनि ज्ञान विकासिनि गानमये अनुदिन मर्चित कुंकुम धूसर भूषित वासित वाद्यनुते कनकधरा स्तुति वैभव वंदित शंकर देशिक मान्य पदे जय जय हे मधुसूदन कामिनि विजय लक्ष्मी सदपालय माम् प्रणत सुरेश्वरि भारती भार्गवी शोक विनाशिनी रत्नमये मणिमय भूषित कर्ण विभूषण शांति समावृत हास्य मुखे नवनिधि दायिनि कलिमल हारिणि कामित फल प्रद हस्तयुते जय जय हे मधुसूदन कामिनि विद्या लक्ष्मी सदपालय माम् धिमि धिमि धिन धिमि धिन धिमि धिन धिमि दुन्दुभिनाद सुपूर्णमये घुम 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 शंख निनाद सुवाद्यनुते वेद पुराण इतिहास सुपूजित वैदिक मार्ग प्रदर्शयुते जय जय हे मधुसूदन कामिनि धन लक्ष्मी रूपेण पालय माम् अथ श्री कुबेर स्तोत्र कुबेरो धनदः श्रीदः राजराजो धनेश्वरः धनलक्ष्मी प्रियतमो धनाढ्यो धनिक प्रियः दाक्षिण्यो धर्मनिरतः दयावन्तो दृढव्रतः दिव्यलक्षण संपन्नो दीनार्तिजन रक्षकः धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः दयारूपो धर्मबुद्धि धर्म संरक्षणोत्सुकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः नवनागसमाराध्यो नवसंख्याप्रवर्तकः मान्यश्चैत्ररथाधीशः महागुणगणान्वितः याज्ञिको यजनासक्तः यज्ञभुग्यज्ञरक्षकः राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेषाढ्यः वियद्गमनमानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्षप्रियतमो विरागी विश्वतोमुखः सर्वव्याप्तो सदानन्दः सर्वशक्तिसमन्वितः सामदानरतः सौम्यः सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः सामगानप्रियः साक्षात् विभवश्रीविराजितः अश्ववाहनसम्प्रीतो अखिलाण्डप्रवर्तकः अव्ययोर्चनसम्प्रीतः अमृतास्वादनप्रियः अलकापुरसंवासी अहङ्कारविवर्जितः उदारबुद्धिरुद्दाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो मलविग्रहः लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः
शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः शङ्खहस्तधरः श्रीमान् परं ज्योतिः परात्परः समाधिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्नः तरुणादित्यसन्निभः दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः प्रातः काले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने तेन प्राप्नोति पुरुषः श्रियं देवेन्द्रसन्निभाम्। अथ श्री शुक्र कवच। ओम अस्य श्री शुक्र कवच स्तोत्र मंत्रस्य भारद्वाज ऋषिः अनुष्टुप् छन्दः श्री शुक्रो देवता शुक्र प्रीत्यर्थे जपे विनियोगः। मृणालकुन्देन्दुपयोज सुप्रभं पीताम्बरं प्रसृतमक्षमालिनं समस्तशास्त्रार्थविधिं महान्तं ध्यायेत् कविं वाञ्छितमर्थसिद्धये। ओम शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः नेत्रे दैत्यगुरुः पातु श्रोत्रे मे चन्दनद्युतिः पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः वचनं चोषणः पातु कण्ठं श्रीकण्ठभक्तिमान् भुजौ तेजोनिधिः पातु कुक्षिं पातु मनोरजः नाभिं भृगुसुतः पातु मध्यं पातु महीप्रियः कटिं मे पातु विश्वात्मा ऊरू मे सुरपूजितः जानुं जाड्यहरः पातु जङ्घे ज्ञानवतां वरः गुल्फौ गुणनिधिः पातु पातु पादौ वराम्बरः सर्वाण्यङ्गानि मे पातु स्वर्णमाला परिष्कृतः य इदं कवचं दिव्यं पठति श्रद्धयान्वितः न तस्य जायते पीडा भार्गवस्य प्रसादतः। अथ श्री शुक्र स्तोत्र। शृण्वन्तु मुनयः सर्वे शुक्रस्तोत्रमिदं शुभं रहस्यं सर्वभूतानां शुक्रप्रीतिकरं शुभम् ईशां संकीर्तनान् नित्यं सर्वान् कामान् वाप्नुयात् तानि शुक्रस्य नामानि कथयामि शुभानि च। शुक्रः शुभग्रहः श्रीमान् वर्षकृत् वर्षविघ्नकृत् तेजोनिधिर्ज्ञानदाता योगी योगविदां वरः दैत्यसञ्जीवनो धीरो दैत्यनेतोषणा कविः नीतिकर्ता ग्रहाधीशो विश्वात्मा लोकपूजितः शुक्लमाल्याम्बरधरः श्रीचन्दनसमप्रभः अक्षमालाधरः काव्यः तपोमूर्तिर्धनप्रदः चतुर्विंशतिनामानि अष्टोत्तरशतं यथा देवस्याग्रे विशेषेण पूजां कृत्वा विधानतः य इदं पठति स्तोत्रं भार्गवस्य महात्मनः विषमस्थोऽपि भगवान् तुष्टः स्यान्नात्र संशयः। स्तोत्रं भृगोरिदमनन्तगुणप्रदं यो भक्त्या पठेच्च मनुजो नियतः शुचिः सन् प्राप्नोति नित्यमतुलां श्रियमीप्सितार्थान् राज्यं समस्तधनधान्ययुतां समृद्धिं श्रीगणेशलक्ष्मी कुबेरदेव शुक्रदेवार्पणमस्तु। अथ श्री गणेशलक्ष्मी स्तोत्र। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितं अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः
तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। अथ श्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरणमयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं। यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं। श्रियं देवीमुपभये श्रीर्मा देवी रजुषतां। कांसोऽस्मितां हिरण्यप्राकारा मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं। पद्मे स्थितां पद्मवर्णां तामिहोपभये श्रियं। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां। तां पद्मिनीमीं शरणमहं प्रपद्ये। लक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातु वनस्पतिस्तौ वृक्षोऽथ बिल्वः। तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः। उपैतु मां देवसखः कीर्तिश्च मणिनाशः। प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम्। अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम्। ईश्वरीं सर्वभूतानां तामिहोपभये श्रियं। मनसः काममाकुतिं वाचः सत्यमसीमहि। पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजा भूता मयि सम्भव कर्दम। श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिकलितवस मे गृहे। निच देवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं। चन्द्रां हिरणमयीं लक्ष्मीं जातवेदो म आवह। आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं। सूर्यां हिरणमयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं। यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहम्। यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहम्। श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। अथ श्री कनकधारा स्तोत्रम्। अङ्गं हरिः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम्। अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुरविदधति वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि। मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः। विश्वामरेन्द्रपदवीभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविदविशोऽपि। ईशन्निषीदतु मयि क्षणमीक्षणार्धम्। इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम्। आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम्। भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः बाह्वन्तरे मधुजितः स्त्रितकौस्तुभेया। हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला। कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारेः। धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः। भद्राणि मे दिशतु भार्गवनन्दनायाः
प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्डे दुष्कर्मघर्ममपनीय चिराय दूरम् नारायणप्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधि सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यं दिगहस्तिभिः कनककुम्भमुखावसृष्ट स्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रं कृतिमं दयायाः स्तुवन्ति ये स्तुतिभिरमीभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः। अथ श्री अष्टलक्ष्मी स्तोत्रम्। सुमनसवन्दितसुन्दरि माधवि चन्द्रसहोदरि हेममयि मुनिगणमण्डितमोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते पङ्कजवासिनि देवसुपूजित सद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदन कामिनि आदिलक्ष्मि सदपालय माम् अहि कलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदन कामिनि धान्यलक्ष्मि सदपालय माम् जय वरवर्णिनि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजित शीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मि सदपालय माम् जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रदशास्त्रमये रथगजतुरगपदादिसमावृत परिजनमण्डितलोकनुते हरिहर ब्रह्म सुपूजित सेवित तापनिवारिणि पादयुते जय जय हे मधुसूदन कामिनि गजलक्ष्मी रूपेण पालय माम् अहि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहितैषिणि
स्वर सप्तभूषित गान नुते सकल सुरासुर देव मुनीश्वर मानव वंदित पादयुते जय जय हे मधुसूदन कामिनि संतान लक्ष्मी त्वं पालय माम् जय कमलासनि सद्गतिदायिनि ज्ञान विकासिनि गानमये अनुदिन मर्चित कुंकुम धूसर भूषित वासित वाद्यनुते कनकधरा स्तुति वैभव वंदित शंकर देशिक मान्य पदे जय जय हे मधुसूदन कामिनि विजय लक्ष्मी सदा पालय माम् प्रणत सुरेश्वरि भारती भार्गवी शोक विनाशिनी रत्नमये मणिमय भूषित कर्ण विभूषण शांति समावृत हास्य मुखे नवनिधि दायिनि कलिमल हारिणि कामित फल प्रद हस्तयुते जय जय हे मधुसूदन कामिनि विद्या लक्ष्मी सदा पालय माम् धिमि धिमि धिन धिमि धिन धिमि धिन धिमि दुन्दुभिनाद सुपूर्णमये घुम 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 शंख निनाद सुवाद्यनुते वेद पुराण इतिहास सुपूजित वैदिक मार्ग प्रदर्शयुते जय जय हे मधुसूदन कामिनि धन लक्ष्मी रूपेण पालय माम् अथ श्री कुबेर स्तोत्र कुबेरो धनदः श्रीदः राजराजो धनेश्वरः धनलक्ष्मी प्रियतमो धनाढ्यो धनिकप्रियः दाक्षिण्यो धर्मनिरतः दयावन्तो दृढव्रतः दिव्यलक्षणसम्पन्नो दीनार्तिजनरक्षकः धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सुकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः नवनागसमाराध्यो नवसंख्याप्रवर्तकः मान्यश्चैत्ररथाधीशः महागुणगणान्वितः याज्ञिको यजनासक्तः यज्ञभुग्यज्ञरक्षकः राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेषाढ्यः वियद्गमनमानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्षप्रियतमो विरागी विश्वतोमुखः सर्वव्याप्तो सदानन्दः सर्वशक्तिसमन्वितः सामदानरतः सौम्यः सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः सामगानप्रियः साक्षात् विभवश्रीविराजितः अश्ववाहनसम्प्रीतो अखिलाण्डप्रवर्तकः अव्ययोर्चनसम्प्रीतः अमृतास्वादनप्रियः अलकापुरसंवासी अहङ्कारविवर्जितः उदारबुद्धिरुद्दाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो मलविग्रहः लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः शङ्खहस्तधरः श्रीमान् परं ज्योतिः परात्परः समाधिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्नः तरुणादित्यसन्निभः दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः प्रातः काले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने तेन प्राप्नोति पुरुषः श्रियं देवेन्द्रसन्निभाम् अथ श्री शुक्र कवच ओम अस्य श्री शुक्र कवच स्तोत्र मंत्रस्य भारद्वाज ऋषिः अनुष्टुप् छन्दः
श्रीशुक्रो देवता शुक्रप्रीत्यर्थे जपे विनियोगः। मृणालकुन्देन्दुपयोजसुप्रभं पीताम्बरं प्रसृतमक्षमालिनं समस्तशास्त्रार्थविधिं महान्तं ध्यायेत् कविं वाञ्छितमर्थसिद्धये। ॐ शिरो मे भार्गवः पातु, भालं पातु ग्रहाधिपः, नेत्रे दैत्यगुरुः पातु, श्रोत्रे मे चन्दनद्युतिः, पातु मे नासिकां काव्यो, वदनं दैत्यवन्दितः, वचनं चोषणः पातु, कण्ठं श्रीकण्ठभक्तिमान्, भुजौ तेजोनिधिः पातु, कुक्षिं पातु मनोरजः, नाभिं भृगुसुतः पातु, मध्यं पातु महीप्रियः, कटिं मे पातु विश्वात्मा, ऊरू मे सुरपूजितः, जानुं जाड्यहरः पातु, जङ्घे ज्ञानवतां वरः, गुल्फौ गुणनिधिः पातु, पातु पादौ वराम्बरः, सर्वाण्यङ्गानि मे पातु, स्वर्णमाला परिष्कृतः, य इदं कवचं दिव्यं पठति श्रद्धयान्वितः, न तस्य जायते पीडा भार्गवस्य प्रसादतः। अथ श्री शुक्र स्तोत्रम्। शृण्वन्तु मुनयः सर्वे, शुक्रस्तोत्रमिदं शुभं, रहस्यं सर्वभूतानां, शुक्रप्रीतिकरं शुभम्। ईशां संकीर्तनान् नित्यं सर्वान् कामान् वाप्नुयात्। तानि शुक्रस्य नामानि कथयामि शुभानि च। शुक्रः शुभग्रहः श्रीमान्, वर्षकृत् वर्षविघ्नकृत्, तेजोनिधिर्ज्ञानदाता, योगी योगविदां वरः, दैत्यसञ्जीवनो धीरो, दैत्यनेतोषणा कविः, नीतिकर्ता ग्रहाधीशो, विश्वात्मा लोकपूजितः, शुक्लमाल्याम्बरधरः श्रीचन्दनसमप्रभः, अक्षमालाधरः काव्यः, तपोमूर्तिर्धनप्रदः, चतुर्विंशतिनामानि अष्टोत्तरशतं यथा, देवस्याग्रे विशेषेण पूजां कृत्वा विधानतः। य इदं पठति स्तोत्रं भार्गवस्य महात्मनः, विषमस्थोऽपि भगवान् तुष्टः स्यान्नात्र संशयः। स्तोत्रं भृगोरिदमनन्तगुणप्रदं यो भक्त्या पठेच्च मनुजो नियतः शुचिः सन्, प्राप्नोति नित्यमतुलां श्रियमीप्सितार्थान्, राज्यं समस्तधनधान्ययुतां समृद्धिं। श्रीगणेशलक्ष्मी कुबेरदेव शुक्रदेवार्पणमस्तु। अथ श्री गणेशलक्ष्मी स्तोत्रम्। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने, दुष्टारिष्टविनाशाय पराय परमात्मने, लम्बोदरं महावीर्यं नागयज्ञोपशोभितं, अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव, चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः, इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः, तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। अथ श्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरणमयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं, यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं, श्रियं देवीमुपभये श्रीर्मा देवी रजुषतां। कांसोऽस्मितां हिरण्यप्राकारा मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं, पद्मे स्थितां पद्मवर्णां तामिहोपभये श्रियं। चन्द्रां प्रभासां यशसा ज्वलन्तीं
श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातु वनस्पतिस्तौ वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपभये श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकलितवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान् विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् अथ श्री कनकधारा स्तोत्रम् अङ्गं हरिः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुरविदधति वदने मुरारिः प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदवीभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविदविशोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः बाह्वन्तरे मधुजितः स्त्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैतभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्धम् मन्दालसं च मकरालयकन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्डे दुष्कर्मघर्ममपनीय चिराय दूरम् नारायणप्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति
सृष्टिस्थितिप्रलयकीलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधि सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरिप्रसीद मह्यं दिगहस्तिभिः कनककुम्भमुखावसृष्ट स्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रं कृतिमं दयायाः स्तुवन्ति ये स्तुतिभिरमीभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः। अथ श्री अष्टलक्ष्मी स्तोत्रम्। सुमनसवन्दित सुन्दरि माधवी चन्द्रसहोदरि हेममयि मुनिगणमण्डित मोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते पङ्कजवासिनि देवसुपूजित सद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदन कामिनि आदिलक्ष्मि सदपालय माम् अहि कलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदन कामिनि धान्यलक्ष्मि सदपालय माम् जय वरवर्णिनि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजित शीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मि सदपालय माम् जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रदशास्त्रमये रथगजतुरगपदादिसमावृत परिजनमण्डितलोकनुते हरिहर ब्रह्म सुपूजित सेवित तापनिवारिणि पादयुते जय जय हे मधुसूदन कामिनि गजलक्ष्मी रूपेण पालय माम् अहि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहितैषिणि स्वरसप्तभूषित गाननुते सकलसुरासुरदेवमुनीश्वर मानववन्दित पादयुते जय जय हे मधुसूदन कामिनि सन्तानलक्ष्मि त्वं पालय माम् जय कमलासनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदिनमर्चित कुङ्कुमधूसर भूषित वासित वाद्यनुते कनकधरा स्तुति वैभववन्दित शङ्कर देशिक मान्यपदे जय जय हे मधुसूदन कामिनि विजयलक्ष्मि सदपालय माम् प्रणत सुरेश्वरि भारति भार्गवि शोकविनाशिनि रत्नमये मणिमय भूषित कर्णविभूषण शान्ति समावृत हास्यमुखे नवनिधिदायिनि कलिमलहारिणि
कामितफलप्रदहस्तयुते जय जय हे मधुसूदन कामिनि विद्यालक्ष्मी सदा पालय माम्। धिमि धिमि धिन् धिमि धिन् धिमि धिन् धिमि दुन्दुभिनाद सुपूर्णमये घुम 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 शङ्खनिनाद सुवाद्यनुते वेद पुराण इतिहास सुपूजित वैदिक मार्ग प्रदर्शयुते जय जय हे मधुसूदन कामिनि धनलक्ष्मी रूपेण पालय माम्। अथ श्री कुबेर स्तोत्र। कुबेरो धनदः श्रीदः राजराजो धनेश्वरः धनलक्ष्मी प्रियतमो धनाढ्यो धनिकप्रियः दाक्षिण्यो धर्मनिरतः दयावन्तो दृढव्रतः दिव्यलक्षणसम्पन्नो दीनार्तिजनरक्षकः धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सुकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः नवनागसमाराध्यो नवसङ्ख्याप्रवर्तकः मान्यश्चैत्ररथाधीशः महागुणगणान्वितः याज्ञिको यजनासक्तः यज्ञभुग्यज्ञरक्षकः राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेषाढ्यः वियद्गमनमानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्षप्रियतमो विरागी विश्वतोमुखः सर्वव्याप्तो सदानन्दः सर्वशक्तिसमन्वितः सामदानरतः सौम्यः सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः सामगानप्रियः साक्षात् विभवश्रीविराजितः अश्ववाहनसम्प्रीतो अखिलाण्डप्रवर्तकः अव्ययोर्जनसम्प्रीतः अमृतास्वादनप्रियः अलकापुरसंवासी अहङ्कारविवर्जितः उदारबुद्धिरुद्दाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो मलविग्रहः लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः शङ्खहस्तधरः श्रीमान् परं ज्योतिः परात्परः समाधिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्नः तरुणादित्यसन्निभः दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः प्रातः काले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने तेन प्राप्नोति पुरुषः श्रियं देवेन्द्रसन्निभाम्। अथ श्री शुक्रकवच। ओम अस्य श्री शुक्रकवच स्तोत्रमन्त्रस्य भारद्वाज ऋषिः अनुष्टुप् छन्दः श्री शुक्रो देवता शुक्रप्रीत्यर्थे जपे विनियोगः। मृणालकुन्देन्दुपयोजसुप्रभं पीताम्बरं प्रसृतमक्षमालिनं समस्तशास्त्रार्थविधिं महान्तं ध्यायेत् कविं वाञ्छितमर्थसिद्धये। ओम शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः नेत्रे दैत्यगुरुः पातु श्रोत्रे मे चन्दनद्युतिः पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः वचनं चोषणः पातु कण्ठं श्रीकण्ठभक्तिमान् भुजौ तेजोनिधिः पातु कुक्षिं पातु मनोव्रजः नाभिं भृगुसुतः पातु मध्यं पातु महीप्रियः कटिं मे पातु विश्वात्मा
ऊरू मे सुरपूजितः जानुं जाड्यहरः पातु जङ्घे ज्ञानवतां वरः गुल्फौ गुणनिधिः पातु पातु पादौ वराम्बरः सर्वाण्यङ्गानि मे पातु स्वर्णमाला परिष्कृतः य इदं कवचं दिव्यं पठति श्रद्धयान्वितः न तस्य जायते पीडा भार्गवस्य प्रसादतः। अथ श्री शुक्र स्तोत्र। शृण्वन्तु मुनयः सर्वे शुक्रस्तोत्रमिदं शुभं रहस्यं सर्वभूतानां शुक्रप्रीतिकरं शुभम् ईशां संकीर्तनान् नित्यं सर्वान् कामान् वाप्नुयात् तानि शुक्रस्य नामानि कथयामि शुभानि च। शुक्रः शुभग्रहः श्रीमान् वर्षकृत् वर्षविघ्नकृत् तेजोनिधिर्ज्ञानदाता योगी योगविदां वरः दैत्यसञ्जीवनो धीरो दैत्यनेतोषणा कविः नीतिकर्ता ग्रहाधीशो विश्वात्मा लोकपूजितः शुक्लमाल्याम्बरधरः श्रीचन्दनसमप्रभः अक्षमालाधरः काव्यः तपोमूर्तिर्धनप्रदः चतुर्विंशतिनामानि अष्टोत्तरशतं यथा देवस्याग्रे विशेषेण पूजां कृत्वा विधानतः य इदं पठति स्तोत्रं भार्गवस्य महात्मनः विषमस्थोऽपि भगवान् तुष्टः स्यान्नात्र संशयः। स्तोत्रं भृगोरिदमनन्तगुणप्रदं यो भक्त्या पठेच्च मनुजो नियतः शुचिः सन् प्राप्नोति नित्यमतुलां श्रियमीप्सितार्थान् राज्यं समस्तधनधान्ययुतां समृद्धिं श्रीगणेशलक्ष्मी कुबेरदेव शुक्रदेवार्पणमस्तु। अथ श्री गणेशलक्ष्मी स्तोत्र। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। अथ श्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरणमयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपभये श्रीर्मा देवी रजुषतां कांसोऽस्मितां हिरण्यप्राकारा मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपभये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातु वनस्पतिस्तौ वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठा मलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपभये श्रियं
मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकलितवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योष्वान् विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। अथ श्री कनकधारा स्तोत्रम्। अङ्गं हरिः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुरविदधति वदने मुरारिः प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदवीभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविदविशोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः बाह्वन्तरे मधुजितः स्त्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैतभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्धम् मन्दालसं च मकरालयकन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्डे दुष्कर्मघर्ममपनीय चिराय दूरम् नारायणप्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः गीर्देवतीति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधि
सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरिप्रसीद मह्यम् दिगहस्तिभिः कनककुम्भमुखावसृष्ट स्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रं कृतिमं दयायाः स्तुवन्ति ये स्तुतिभिरमीभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः। अथ श्री अष्टलक्ष्मी स्तोत्रम्। सुमनसवन्दित सुन्दरि माधवी चन्द्रसहोदरि हेममयि मुनिगणमण्डित मोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते पङ्कजवासिनि देवसुपूजित सद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदन कामिनि आदिलक्ष्मि सदपालय माम् अहि कलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदन कामिनि धान्यलक्ष्मि सदपालय माम् जय वरवर्णिनि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजित शीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मि सदपालय माम् जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रदशास्त्रमये रथगजतुरगपदादिसमावृत परिजनमण्डितलोकनुते हरिहर ब्रह्म सुपूजित सेवित तापनिवारिणि पादयुते जय जय हे मधुसूदन कामिनि गजलक्ष्मी रूपेण पालय माम् अहि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहितैषिणि स्वरसप्तभूषित गाननुते सकलसुरासुरदेवमुनीश्वर मानववन्दित पादयुते जय जय हे मधुसूदन कामिनि सन्तानलक्ष्मि त्वं पालय माम् जय कमलासनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदिनमर्चित कुङ्कुमधूसर भूषित वासित वाद्यनुते कनकधरा स्तुति वैभववन्दित शङ्कर देशिक मान्यपदे जय जय हे मधुसूदन कामिनि विजयलक्ष्मि सदपालय माम् प्रणत सुरेश्वरि भारति भार्गवि शोकविनाशिनि रत्नमये मणिमय भूषित कर्णविभूषण शान्ति समावृत हास्यमुखे नवनिधिदायिनि कलिमलहारिणि कामितफलप्रदहस्तयुते जय जय हे मधुसूदन कामिनि विद्यालक्ष्मि सदपालय माम् धिमि धिमि धिन् धिमि धिन् धिमि धिन् धिमि दुन्दुभिनाद सुपूर्णमये घुम घुम घुं घुम घुं घुम घुं घुम शङ्खनिनाद सुवाद्यनुते वेद पुराण इतिहास सुपूजित वैदिक मार्ग प्रदर्शयुते जय जय हे मधुसूदन कामिनि धनलक्ष्मी रूपेण पालय माम् अथ श्री कुबेर स्तोत्रम्। कुबेरो धनदः श्रीदः राजराजो धनेश्वरः धनलक्ष्मी प्रियतमो धनाढ्यो धनिकप्रियः दाक्षिण्यो धर्मनिरतः दयावन्तो दृढव्रतः दिव्यलक्षणसम्पन्नो दीनार्तिजनरक्षकः
धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः दयारूपो धर्मबुद्धि धर्मसंरक्षणोत्सुकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः नवनागसमाराध्यो नवसङ्ख्याप्रवर्तकः मान्यश्चैत्ररथाधीशः महागुणगणान्वितः याज्ञिको यजनासक्तः यज्ञभुग्यज्ञरक्षकः राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेषाढ्यः वियद्गमनमानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्षप्रियतमो विरागी विश्वतोमुखः सर्वव्याप्तो सदानन्दः सर्वशक्तिसमन्वितः सामदानरतः सौम्यः सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः सामगानप्रियः साक्षात् विभवश्रीविराजितः अश्ववाहनसम्प्रीतो अखिलाण्डप्रवर्तकः अव्ययोर्जनसम्प्रीतः अमृतास्वादनप्रियः अलकापुरसंवासी अहङ्कारविवर्जितः उदारबुद्धिरुद्दाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो मलविग्रहः लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः शङ्खहस्तधरः श्रीमान् परं ज्योतिः परात्परः समाधिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्नः तरुणादित्यसन्निभः दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः प्रातः काले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने तेन प्राप्नोति पुरुषः श्रियं देवेन्द्रसन्निभाम्। अथ श्री शुक्र कवच। ओम अस्य श्री शुक्र कवच स्तोत्र मंत्रस्य भारद्वाज ऋषिः अनुष्टुप् छन्दः श्री शुक्रो देवता शुक्र प्रीत्यर्थे जपे विनियोगः। मृणालकुन्देन्दुपयोज सुप्रभं पीताम्बरं प्रसृतमक्षमालिनं समस्तशास्त्रार्थविधिं महान्तं ध्यायेत् कविं वाञ्छितमर्थसिद्धये। ओम शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः नेत्रे दैत्यगुरुः पातु श्रोत्रे मे चन्दनद्युतिः पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः वचनं चोषणः पातु कण्ठं श्रीकण्ठभक्तिमान् भुजौ तेजोनिधिः पातु कुक्षिं पातु मनोरजः नाभिं भृगुसुतः पातु मध्यं पातु महीप्रियः कटिं मे पातु विश्वात्मा ऊरू मे सुरपूजितः जानुं जाड्यहरः पातु जङ्घे ज्ञानवतां वरः गुल्फौ गुणनिधिः पातु पातु पादौ वराम्बरः सर्वाण्यङ्गानि मे पातु स्वर्णमाला परिष्कृतः य इदं कवचं दिव्यं पठति श्रद्धयान्वितः न तस्य जायते पीडा भार्गवस्य प्रसादतः। अथ श्री शुक्र स्तोत्रम्। शृण्वन्तु मुनयः सर्वे शुक्रस्तोत्रमिदं शुभं रहस्यं सर्वभूतानां शुक्रप्रीतिकरं शुभम् ईशां संकीर्तनान् नित्यं सर्वान् कामान् वाप्नुयात्। तानि शुक्रस्य नामानि कथयामि शुभानि च। शुक्रः शुभग्रहः श्रीमान् वर्षकृत् वर्षविघ्नकृत् तेजोनिधिर्ज्ञानदाता
योगी योगविदां वरः दैत्यसञ्जीवनो धीरो दैत्यनेतोषणा कविः नीतिकर्ता ग्रहाधीशो विश्वात्मा लोकपूजितः शुक्लमाल्याम्बरधरः श्रीचन्दनसमप्रभः अक्षमालाधरः काव्यः तपोमूर्तिर्धनप्रदः चतुर्विंशतिनामानि अष्टोत्तरशतं यथा देवस्याग्रे विशेषेण पूजां कृत्वा विधानतः य इदं पठति स्तोत्रं भार्गवस्य महात्मनः विषमस्थोऽपि भगवान् तुष्टः स्यान्नात्र संशयः स्तोत्रं भृगोरिदमनन्तगुणप्रदं यो भक्त्या पठेच्च मनुजो नियतः शुचिः सन् प्राप्नोति नित्यमतुलां श्रियमीप्सितार्थान् राज्यं समस्तधनधान्ययुतां समृद्धिं श्रीगणेशलक्ष्मी कुबेरदेव शुक्रदेवार्पणमस्तु।